अथ वंशवृद्धिकरं दुर्गाकवचम्। ॐ श्री गणेशाय नमः। ॐ भगवन् देवदेवेश कृपया त्वं जगत्प्रभो वंशाख्यकवचं ब्रूहि मह्यं शिष्याय ते नघ। यस्य प्रभावात् देवेश वंशवृद्धिर्हि जायते। सूर्य उवाच शृण्वत्र प्रवक्ष्यामि वंशाख्यं कवचं शुभम्। सन्तानवृद्धिर्यत्पठनात् गर्भरक्षा सदा नृणाम्। वन्ध्यापि लभते पुत्रं काकवन्ध्या सुतैर्युताम्। मृतवत्सा सुपुत्रा स्यास्रवद्गर्भस्थिरप्रजाम्। अपुष्पा पुष्पिणी यस्य धारणाश्च सुखप्रसूः। कन्या प्रजापुत्रिणी स्याद्येतत्स्तोत्र प्रभावतः। भूतप्रेतादिजा बाधा या बाधा कुलदोषजा। ग्रहबाधा देवबाधा बाधा शत्रुकृता च या। भस्मीभवन्ति सर्वास्ता कवचस्य प्रभावतः। सर्वे रोगा विनश्यन्ति सर्वे बालग्रहाश्च ये। अथ दुर्गा कवचम्। ॐ पूर्वं रक्षतु वाराही चाग्नेय्याम् अम्बिका स्वयम्। दक्षिणे चण्डिका रक्षेन्नैऋत्यां शववाहिनी। वाराही पश्चिमे रक्षेद्वायव्यां च महेश्वरी। उत्तरे वैष्णवीं रक्षेत् ईशाने सिंहवाहिनी। ऊर्ध्वां तु शारदा रक्षेद्दधौ रक्षतु पार्वती। शाकम्भरी शिरो रक्षेन्मुखं रक्षतु भैरवी। कण्ठं रक्षतु चामुण्डा हृदयं रक्षतात् शिवा। ईशानी च भुजौ रक्षेत् कक्षिं नाभिं च कालिका। अपर्णा ह्युदरं रक्षेत् कटिं बस्तिं शिवप्रिया। ऊरू रक्षतु कौमारी जया जानुद्वयं तथा। गोफौ पादौ सदा रक्षेत् ब्रह्माणी परमेश्वरी। सर्वाङ्गानि सदा रक्षेत् दुर्गा दुर्गार्तिनाशिनी। नमो देव्यै महादेव्यै दुर्गायै सततं नमः। पुत्रसौख्यं देहि देहि गर्भरक्षां कुरुष्व नः। ॐ ह्रीं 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 श्रीं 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 ऐं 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 महाकाली महालक्ष्मी महासरस्वती रूपायै नवकोटिमूर्त्यै दुर्गायै नमः। ॐ ह्रीं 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 दुर्गार्तिनाशिनी
सन्तानसौख्यम् देहि देहि बन्ध्यत्वम् मृतवत्सत्वम् च हर हर गर्भरक्षाम् कुरु कुरु सकलाम् बाधाम् कुलजाम् बाह्यजाम् कृतामकृताम् च नाशय नाशय सर्वगात्राणि रक्ष रक्ष गर्भम् पोषय पोषय सर्वोपद्रवम् शोषय शोषय स्वाहा फलश्रुतिः अनेन कवचेनाङ्गम् सप्तभाराभिमन्त्रितम् रतस्नातजलम् पीत्वा भवेद्गर्भवते ध्रुवम् गर्भपातभये पीत्वा दृढगर्भा प्रजायते अनेन कवचेनाथ निशागमे सर्वबाधा विनिर्मुक्ता गर्भिणी स्यान्न संशयः अनेन कवचेनेह ग्रन्थिम् रक्तदोरकम् कटिदेशे धारयन्ती सुपुत्रसुखभागिनी असूतपुत्रमिन्द्राणाम् जयन्तम् यत्प्रभावतः गुरुपदिष्टम् वंशाख्यम् कवचम् तदिदम् सुखे गुह्याद्गुह्यतरम् चेदम् न प्रकाश्यम् हि सर्वतः धारणात् पठनादस्य वंशच्छेदो न जायते बाला विनश्यन्ति पतन्ति गर्भास्तत्र बलाः कष्टयुताश्च बन्ध्याः बालग्रहैर्भूतगणैश्च रोगैर्न यत्र धर्माचरणम् ग्रहे स्यात् ॐ इति श्रीज्ञानभास्करे वंशवृद्धिकरम् वंशदुर्गाकवचम् सम्पूर्णम्।